अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि
कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते।
अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि
कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूजते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूजते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूजते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूजते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूजते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूजते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूजते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य
ಶ್ರೀರಾಮ ಪೂಜತೆ ಪ್ರಸ್ಥಾನ ಕರಿಷ್ಯಾಮಿ ಕಾರ್ಯಸಿದ್ಧಿ ಭವಂತು ಅಸ್ತೆ.